ॐ अस्य श्रीललिता कवचस्तवरत्नमन्त्रस्य आनन्दभैरवर्षि अमृत्विराट्छन्द श्री महात्रिपुरसुन्दरी ललिताम्बादेवता ॐ श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितं वागीशादिसमस्तभूतजननीं मञ्जे शिवाकारगे कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्गस्थितं कान्तां चिन्मयकामकोटिनिलयां श्री ब्रह्मविद्यां भजे ॐ ककारः पातु शीर्षं मे एकारः पातु बालकम् इकारः चक्षुषी पातु श्रोत्रे रक्षेल्लकारगा ह्रीङ्गारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञ हकारः पातु कण्ठं मे सकारः स्कन्ददेशकं ककारो हृदयं पातु हकारो जठरं तथा लकारो नाभिदेशं तु ह्रीङ्गारः पातु गुह्यकं कामकूडः सदा पातु कटितेशं ममावतु सकारः पातु चोरु मे ककारः पातु जारुणि लकारः पातु जङ्घे मे ह्रीङ्गारः पातु गुल्भगौ शक्तिकूडं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत् कवचं योजपेन्नरा प्रत्यहं नियता प्रातस्तस्य लोकवशं वदा इति ब्रह्मदेवकृतं ललिता मूलमन्त्रकवचं सम्पूर्णम्। ॐ ऐं ह्रीं श्रीं ललिताम्बायै नमः।